उत्तिष्ठोत्तिष्ठ विनायका उत्तिष्ठ गौरीतनया उत्तिष्ठ स्कन्दाग्रजा त्रैलोक्यं मङ्गलं कुरु। उत्तिष्ठोत्तिष्ठ विनायका उत्तिष्ठ गौरीतनया उत्तिष्ठ स्कन्दाग्रजा त्रैलोक्यं मङ्गलं कुरु। अत्र्यादिसप्तऋषयः समुपास्य सन्ध्यामाकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितं प्रपन्नाः श्रीविघ्ननायक विभो तव सुप्रभातम्। अत्र्यादिसप्तऋषयः समुपास्य सन्ध्यामाकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितं प्रपन्नाः श्रीविघ्ननायक विभो तव सुप्रभातम्। ईषत्प्रफुल्लसरसीरुहनारिकेळपूगद्रुमादिसु मनोहरपालिकानाम् अवाति मन्दमनिलः सह दिव्यगन्धैः श्रीशिवगणाधिप विभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तम पञ्जरस्था पात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमथ केलिशुकाः पठन्ति श्रीविनायकस्वामी विभो तव सुप्रभातम्। तन्त्री प्रकर्ष मधुरस्वनया विपञ्च्या गायत्यनन्तचरितं तव नारदोऽपि भाषा समग्र सकृत्करचारुरम्यं श्रीविघ्नेश्वर देव विभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्ध झङ्कारगीतनिनदैः सह सेवनाय निर्यूत्युपान्तसरसी कमलोदरेभ्यः श्रीवक्रतुण्डदेव विभो तव सुप्रभातम्। योषा गणेन वरदध्नि विमध्यमाने घोषालयेषु दधिमन्थन तीव्रघोषाः रोषात् कलिं विदधते ककुभश्च कुम्भाः श्रीगणनमस्कृत देव विभो तव सुप्रभातम्। पद्मेश मित्रशतपत्रगताळिवर्गाः हर्तुं श्रियं कुवलयस्य निजाङ्गलक्ष्म्याः भेरी निनादमिव बिभ्रति तीव्रनादं श्रीमोदकप्रिय देव विभो तव सुप्रभातम्। सेवा परा शिव सुरेश कृशानुधर्म रक्षोऽम्बुनाथ पवमान धनाधिनाथाः बद्धाञ्जलि प्रविलसन्निज शीर्षदेशाः श्रीमहोदर देव विभो तव सुप्रभातम्। धाटीषु ते विहगराज मृगाधिराज नागाधिराज गजराज हयाधिराजाः स्वस्वाधिकार महिमाधिकमर्थयन्ते श्री अग्रपूज्य देव विभो तव सुप्रभातम्। सूर्येन्दु भौम बुध वाक्पति काव्य सौरी स्वर्भानुकेतु दिविषत् प्रधानाः त्वद्दास दास चरमावधि दास दासाः श्रीगणज्येष्ठ देव विभो तव सुप्रभातम्। त्वत्पादधूलिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्ष निजान्तरङ्गाः कल्पागमाकलनया कुलतां लभन्ते श्रीपाशहस्तदेव विभो तव सुप्रभातम्। भास्वानुदेति विकचानि सरोरुहाणि सम्पूरयन्ति निनदैः ककुबो विहङ्गाः श्रीवैष्णवा सततमर्थितमङ्गलास्ते धामाश्रयन्ति सङ्कष्टहर देवा तव सुप्रभातम्। ब्रह्मादयः सुरवरास्य महर्षयस्ते सन्तः सनन्दनमुखास्त्वत योगिवर्याः धामान्तिके तव हि मङ्गलवस्तु हस्ताः श्रीप्रसन्नवदन देवा तव सुप्रभातम्। इत्थं श्रीविनायक सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते। इत्थं श्रीविनायक सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः। तेषां प्रभातसमये स्मृतिरङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते। स चतुर्मुख षण्मुख पञ्चमुख प्रमुखा किल दैवतमौलिमणे शरणागतवत्सल शौर्यनिधे परिपालय मां गणाधिपते। स चतुर्मुख षण्मुख पञ्चमुख प्रमुखा किल दैवतमौलिमणे शरणागतवत्सल शौर्यनिधे परिपालय मां गणाधिपते। अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधशतैः भरितं त्वरितं गणाधिपते परया कृपया परिपाहि विभो। विना गौरीपुत्रं ननाथो ननाथ सदा ईशपुत्रं स्मरामि स्मरामि। हरे शूर्पकर्णा प्रसीद प्रसीद प्रियं व्यासशिष्या प्रयच्छ प्रयच्छ। अहं दूरतस्ते पदाम्बोजयुग्म प्रणामेच्छयागत्य सेवां करोमि। सकृत्सेवया नित्यसेवाफलं त्वं प्रयच्छ प्रयच्छ प्रभो विघ्ननाशा। अहं दूरतस्ते पदाम्बोजयुग्म प्रणामेच्छयागत्य सेवां करोमि। सकृत्सेवया नित्यसेवाफलं त्वं प्रयच्छ प्रयच्छ प्रभो विघ्ननाशा। अज्ञानिना मया दोषान् अशेषान् विहितान् प्रभो क्षमस्व त्वं हेरम्ब विनायका। अज्ञानिना मया दोषान् अशेषान् विहितान् प्रभो क्षमस्व त्वं हेरम्ब विनायका। अनूपुरार्पित सुजात सुगन्धि पुष्प सौरभ्य सौरभकरौ समसन्निवेशा सौम्या सदानुभवनेऽपि नवानुभाव्यौ श्रीविघ्नराजचरणौ शरणं प्रपद्ये। अनूपुरार्पित सुजात सुगन्धि पुष्प सौरभ्य सौरभकरौ समसन्निवेशा सौम्या सदानुभवनेऽपि नवानुभाव्यौ श्रीविघ्नराजचरणौ शरणं प्रपद्ये। सद्यो विकासि समुदित्वरसान्द्ररागसौरभ्य निर्भर सरोरुह साम्यवार्ताम् सम्यक् साहसपदेषु विलेखयन्तौ श्रीविघ्नराजचरणौ शरणं प्रपद्ये। रेखामयध्वज सुधा कलशातपत्र वज्राङ्कुशाम्बुरुह कल्पकशङ्खचक्रैः भव्यैरलङ्कृततलौ परतत्त्वचिह्नैः श्रीविघ्नराजचरणौ शरणं प्रपद्ये। ताम्रोदरद्युतिपराजित पद्मरागौ बाह्यैर्महोर्भिरभिभूत महेन्द्रनीलौ उद्यन्नकांशुबिरुदस्तशशाङ्कभासौ श्रीविघ्नराजचरणौ शरणं प्रपद्ये। नित्यानमद्विदिशिमादिकिरीटकोटिप्रत्युक्तदीप्तनवरत्नमहः प्ररोहैः नीराजनाविधिमुदारमुपाददानौ श्रीविघ्नराजचरणौ शरणं प्रपद्ये। विनायकपदे परम इत्युदितप्रशंसौ या मध्व उत्स इति भोग्यतयाप्युपातौ भूयस्ततेति तव पाणितलप्रदिष्टौ श्रीविघ्नराजचरणौ शरणं प्रपद्ये। प्रायः प्रपन्न जनता प्रथमावगाह्यौ मातुस्तनाविव शिरोरमृतायमानौ प्राप्तौ परस्परतुलामतुलान्तरौ ते श्रीविघ्नराजचरणौ शरणं प्रपद्ये। तत्त्वोत्तरैः सतत सेव्य पदाम्बुजेन संसारतारकदयार्द्रदृगञ्चलेन सौम्योपयन्तृमुनिना मम दर्शितौ ते श्रीविघ्नराजचरणौ शरणं प्रपद्ये। तत्त्वोत्तरैः सततसेव्यपदाम्बुजेन संसारतारकदयार्द्रदृगञ्चलेन सौम्योपयन्तृमुनिना मम दर्शितौ ते श्रीविघ्नराजचरणौ शरणं प्रपद्ये। सर्वावयन सौन्दर्य सम्पदा सर्वचेतसां सदा सम्मोहनायास्तु विघ्नेशाय मङ्गलम्। सर्वावयन सौन्दर्य सम्पदा सर्वचेतसां सदा सम्मोहनायास्तु विघ्नेशाय मङ्गलम्। नित्याय निरवद्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने विद्याधिपते विघ्नेशाय मङ्गलम्। स्वतः सर्वविदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय विघ्नेशाय मङ्गलम्। परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रायुञ्जे परतत्त्वाय विघ्नेशाय मङ्गलम्। श्रीमत्सुन्दरजामातृमुनिमानसवासने सर्वलोकनिवासाय विघ्नेश्वराय मङ्गलम्। मङ्गलाशासनपर्यैः मदाचायं पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्।